ग्रहाणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतं पीडां हरतु मे रविः। रोहिणी सत्सुधामूर्ति सुधागात्रसुराळनः विषमस्थानसम्भूतं पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत्सरा वृष्टुकृदृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यो प्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिराम महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोद्धकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्चश्च शतशो दशसहस्रः। उत्पातरजो जगतां पीडां हरतु मे तमः। पीडां हरतु मे तमः। ग्रहाणमादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतं पीडां हरतु मे रविः। रोहिणी सत्सुधामूर्ति सुधागात्रसुराळनः विषमस्थानसम्भूतं पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत्सरा वृष्टुकृदृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यो प्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिराम महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोद्धकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्चश्च शतशो दशसहस्रः। उत्पातरजो जगतां पीडां हरतु मे तमः। पीडां हरतु मे तमः। ग्रहाणमादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतं पीडां हरतु मे रविः। रोहिणी सत्सुधामूर्ति सुधागात्रसुराळनः विषमस्थानसम्भूतं पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत्सरा वृष्टुकृदृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यो प्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिराम महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोद्धकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्चश्च शतशो दशसहस्रः। उत्पातरजो जगतां पीडां हरतु मे तमः। पीडां हरतु मे तमः। ग्रहाणमादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतं पीडां हरतु मे रविः। रोहिणी सत्सुधामूर्ति सुधागात्रसुराळनः विषमस्थानसम्भूतं पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत्सरा वृष्टुकृदृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यो प्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिराम महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोद्धकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्चश्च शतशो दशसहस्रः। उत्पातरजो जगतां पीडां हरतु मे तमः। पीडां हरतु मे तमः। ग्रहाणमादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतं पीडां हरतु मे रविः। रोहिणी सत्सुधामूर्ति सुधागात्र सुराळनः विषमस्थान सम्भूतं पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत्सरा वृष्टुकृदृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यो प्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिराम महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोद्धकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्चश्च शतशो दशसहस्रः। उत्पातरजो जगतां पीडां हरतु मे तमः। पीडां हरतु मे तमः। ग्रहाणमादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतं पीडां हरतु मे रविः। रोहिणी सत्सुधामूर्ति सुधागात्र सुराळनः। विषमस्थानसम्भूतं पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत्सरा वृष्टुकृदृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यो प्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिराम महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोद्धकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्चश्च शतशो दशसहस्रः। उत्पातरजो जगतां पीडां हरतु मे तमः। पीडां हरतु मे तमः। ग्रहाणमादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतं पीडां हरतु मे रविः। रोहिणी सत्सुधामूर्ति सुधागात्र सुराळनः। विषमस्थानसम्भूतं पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टुकृदृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यो प्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिराम महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोद्धकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्चश्च शतशो दशसहस्रः। उत्पातरजो जगतां पीडां हरतु मे तमः। पीडां हरतु मे तमः। ग्रहाणमादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतं पीडां हरतु मे रविः। रोहिणी सत्सुधामूर्ति सुधागात्रसुराळनः। विषमस्थानसम्भूतं पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत्सदा वृष्टुकृदृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यो प्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्ष शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशिराम महावक्त्रो दीर्घदंष्ट्रो महाबलः। अतनुश्चोद्धकेशश्च पीडां हरतु मे शिखी। अनेकरूपवर्चश्च शतशो दशसहस्रः। उत्पातरजो जगतां पीडां हरतु मे तमः। पीडां हरतु मे तमः।